हरि ओम महादेव सविता प्रसुवजन्यं प्रसुवजन्यपतिं भगायो दिव्यो गंधर्वः केतपुः केतन्नः पुनः दुर्वाजस्पतिर्वा छन्नः स्वदतु तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् विश्वानि देव सवितर्दुरितानि परासु जदभद्रान्तन्न आसु विभक्तारग्निवामहे वसु वश्चित्रस्य राधसा सवितारन्यक्षसम् ब्रह्मणे ब्राह्मणं क्षत्राय राजन्यं मरुद्योपयिष्यन्तपसे शूद्रान्तमसे तस्करन्नारकाय वीराणं पाप्मने क्लीबमाक्रयाय अयोगुवङ्कामाय पुंश्चलुमतिकृष्टाय वागधम्म वृत्ताय सूतं गीताय शैलूकं धर्माय समाचरन्नरिष्ठाय भीमलं धर्माय रे भग्न हसाय कारिमानन्दाय स्त्रीखकं ब्रह्मदे कुमारी पुत्रं मेधायै रथकारन्दैर्जात् यतक्षाणम् तपसे कौलालं मायायै कर्मारग्रूपाय मणिकारग्न शुभे वपग्न शरव्याय इकुकारग्न हेत्ते धनुककारं कर्मणि जाकारं दिष्टाय रज्जु सर्जं मृत्यवे मृगयुमन्तकायश्वनिनम् नदीभ्यः पुवन्यष्टामृक्षीकाभ्यो नैकादम्बुरुगव्याघ्राय दुर्मदङ्गन्धर्वाप्सरोभ्यो व्रात्यं प्रयुग्भ्य उन्मत्सर्पदेवजनेभ्यो प्रतिपदमयेभ्यः कितवमीर्जताय अकितवं पिशाचेभ्यो विदलकारीञ्जातु दानेभ्यः कण्टकीकारीम् सन्धये जारङ्गे हायोपपतिमार्त्यै परिवित्तन्निर्वृत्त्यै परिविदानमराध्या एदिदिखु पतिन्निकृत्यै पेशस्कारीयज्ञसंज्ञानाय स्मरकारीयं प्रकामोऽध्यायो पसदं वरणायानुरुधं बलायोपदम् उत्सादेभ्यः गुब्जं प्रमुदेवामनन्द्वाभ्यात् श्रामकुसुपनायन्दमधर्माय वधिरं पवित्राय विगजं प्रज्ञानाय नक्षत्रदर्शमा शिक्षायै प्रश्निदमुपशिक्षाय अभिप्रश्निदं मर्जादायै प्रश्नविवाकम् अन्मेभ्यो अस्ति पञ्जवायाश्वपं पुष्ट्यै गोपालं वीर्जाय विपालं तेजसे जपालमिरायै कीलाशङ्कीलालाय सुरा कारं मदराय गृहपगुश्रेयसे वित्तधर्माध्यक्षाय अनुक्षत्तारम् भायै दर्वाहारं प्रभाय अग्निदं वृन्दस्य विष्टपाय विखेक्तारं वरधिष्ठाय नाकाय परिवेष्टारं देवलोकाय पेशितारं मनुख्यलोकाय प्रकरितारं सर्वेभ्यो लोकेभ्य उपसेक्तारमवर्त्य वधायोपमन्थितारं मेधा यव्वासः पुल्पूलियं प्रकामाय रजयित्रियम् हृदयेस्तेन हृदयं वैरत्याय पिशुनं विवित्य क्षत्तारमु पद्रष्ट्रायानुक्षत्तारं बलायानुचरं भूम्ने परिगन्धं प्रियाय प्रियवादिनमरिष्ट्या अश्वसादकुस्वर्गाय लोकाय वागदुघं परिगृष्ठाय नाकाय परिवेष्टारम् मन्यवेयस्तापं क्रोधाय निसरञ्जोगाय जोक्तारं शोकायाभिसृतारं क्षेमाय विमुक्तारमुत्कूलनिकूले भ्यस्तृष्ठीनां पपुघेमानस्कृतशीलायाञ्जनि कार्यं नृत्ये कोशकार्यं च मायासुम्
यमसुमथर्मव्यो वतो कांसंवत्सराय प्रजायिणी परिवत्सरायाजाता वत्सरायातीत्वनीमिद वत्सरायातिगदवनीयम् वत्सराय विजर्जराग्न् संवत्सराय पलिग्नीमिदभियोजिन सन्दग्न् साध्येभ्यश्चर्मम् नम् सरोभ्यो दैवरमुपस्थावराभ्यो दाशम् वैषन्ताभ्यो वैन्दन्नड्वलाभ्याम् शुभकलम् पाराय मार्गारमवाराय केवर्तन् दीर्थेभ्यान्नम् विकमेभ्यो मैनालगुस्वनेभ्यः पर्णकङ्गुवाभ्यः किरातगुंसानुभ्यो जम्बकम् पर्वतेभ्यः किम् पूरुखम् बीवत्सायै पौलकसम्वरणाय हिरण्यकारम् तुलाय वाणिजम्बश्चादोखाय ग्लाभिनम् विश्वेभ्यो भूतेभ्यः श्रमलम् भूत्यै जागरणमभूत्यै स्वपनमार्त्यै जनवादिनम् विजृधिया अपगल्वग्सराय प्रच्छिदम् अक्षराजाय गीतवङ्कृतायादिनवदर्शन्द्रेतायै कल्पिनन्द्वापरायादिकल्पिनमस्कन्दाय सभास्थाणुम् मृत्यवे गोव्यक्षमन्दकाय गोघातम् शुधे जोगाम् विक्रेन्दन्तम् विक्षमाण उपतिष्ठति दुःखक्रेताय चरकाचार्यम् वाप्मने शैलगम् प्रतिश्रुत्काय अर्तनङ्गोकाय वकमन्ताय बहुवादिनमनन्ताय मूग शब्दायाडम्बराघातम् मासे वीणावादम् क्रोशाय तूणवद्मम वरस्पराय शङ्घमम् वनाय वनपमन्यतोरण्याय दावपम् धर्माय पुंश्चलुग्हसाय कारिञ्जादशेषाबल्यम् ग्रामण्यम् गणकमभिक्रोशकन्दान्महसि वीणावादम् पाणिग्नन्तूणवद्भन्दनृत्तायानन्दाय तलवम् अग्नये पीवानम् पृथिव्यै पीठसर्पिणम् वायवे चण्डालमन्तरिक्षाय वग्ं शनर्तिनम् दिवे खलति सूर्याय रक्षन् नक्षत्रेभ्यः किर्मिरम् चन्द्रमसे किला समन्ये शुक्लम् बिङ्गाक्षम् रात्रे कृष्णम् बिङ्गाक्षम् अथैतानष्टो विरूपाना लभते दीर्घम् जाति ह्रस्वम् जाति स्थूलम् जाति कृशम् चाति शुक्लम् चाति कृष्णम् चाति कुल्भम् चाति लोमशम् च अशूद्रा अब्राह्मणास्ते प्राजापत्याः मागधः पुंश्चलीकितवः क्लीबो शूद्रा अब्राह्मणास्ते प्राजापत्याः इति त्रिंशत्तमः